श्रीसङ्कष्टनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे
भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः।
पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय
मखादी क्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्य संतापितामृत्य दुःखा चलध्वंस दम्भो लये विष्णवे ते। भुजंगे सतल्पे शयानाकृचंद्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्य संतापितामृत्य दुःखा चलध्वंस दम्भो लये विष्णवे ते। भुजंगे सतल्पे शयानाकृचंद्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्य संतापितामृत्य दुःखा चलध्वंस दम्भो लये विष्णवे ते। भुजंगे सतल्पे शयानाकृचंद्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्य संतापितामृत्य दुःखा चलध्वंस दम्भो लये विष्णवे ते। भुजंगे सतल्पे शयानाकृचंद्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्य संतापितामृत्य दुःखा चलध्वंस दम्भो लये विष्णवे ते। भुजंगे सतल्पे शयानाकृचंद्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् संकटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान्
दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। पुनर्दैत्यान् समायातान् दृष्ट्वा देवाः सवासवः भयां प्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादिनानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्युदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गे सतल्पे शयानाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठे नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। इति श्री पद्मपुराणे पृथुनारद संवादे सङ्कष्टनाशन विष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ओम श्री नारायणाय नमः।